योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांः सहस्रचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। सर्वेषां कार्यक्रमे अस्मिन् स्वागतमस्ति। वयं सर्वेपि जानीमः यत् अद्य अस्माकं भारतवर्षस्य महतः कविगुरोः दार्शनिकस्य लेखकस्य कवि रवीन्द्रनाथ ठाकुर महोदयस्य जन्मदिवसो वर्तते। अतः तेषां जन्मदिवसोपलक्ष्ये अस्माकं कुमार भास्कर वर्मा संस्कृत पुरातनाध्ययन विश्वविद्यालयस्य सर्वदर्शन विभाग पक्षतः सर्वदर्शन मंथन परिषदा च रवीन्द्र जयंती उत्सवः समायोजितः वर्तते। तेषां जयंती उत्सवे अस्मिन् अस्माकं विश्वविद्यालयस्य सर्वदर्शन मंथन परिषदा समायोज्यमानायाः अष्टोत्तरशतव्याख्यानमालायाः अष्टम तथा च नवम व्याख्यान रूपेण व्याख्यानद्वयस्य अपि अत्र आयोजनं भवति। अतः अस्माकम् अनुरोधं स्वीकृत्य अस्माकं निमन्त्रणं स्वीकृत्य ये गुरुचरणाः ये आचार्याः अध्यापकाः अध्यापिकाः विभागाध्यक्षाः कुलपतिचरणाः शोधछात्राः विद्यार्थिनः मम ज्येष्ठाः कनिष्ठाः ये अत्र समागताः सन्ति तेषां सर्वेषां मत्पक्षतः सर्वदर्शन मंथन परिषत् पक्षतः अहं हार्दं स्वागतं करोमि। वयं सर्वेपि जानीमः यत् अस्माकं इयं भारतीयपरम्परा वर्तते यत् यस्य कस्यापि कार्यस्य आरम्भः मङ्गलाचरणेनैव क्रियते। यतो हि विघ्नध्वंसकामो मङ्गलमाचरेत् समाप्तिकामो मङ्गलमाचरेत्। अतः अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्ति हेतुः मङ्गलाचरणं परमावश्यकं वर्तते। अतः अहं मङ्गलाचरणेन अस्य कार्यक्रमस्य आरम्भं कर्तुम् अस्माकं विश्वविद्यालयस्य सर्वदर्शन विभागीयां छात्रां निशितादेवीं निवेदयामि। नमः सर्वेभ्यः। ॐ श्री गणेशाय नमः। श्री गुरुचरणेभ्यो नमः। हरेः ॐ। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्त्वार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदश्वा मरुतः वृष्णिमातरः शुभञ्जावानो विदधे भुजगमायः अग्निजिह्वा मानवः सूरसक्षसो विशवेनो देवा अवशागमन्निह अदरं कर्णेभिः श्रेणुयाम देवा अदरं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुस्तुवांसस्तनुभिर्व्यासे महि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नक्षत्रा जरसन्तनूनाम् पुत्राशो जत्रा पितरो भवन्ति मानो मध्यारीरिहतायुर्गन्तो हरिः ॐ। निशितादेव्यै हार्दं धन्यवादं विज्ञापयामि। अस्मिन् अवसरे
कार्यक्रमेऽस्मिन् अस्माकं मध्ये ये गुरुचरणाः, ये आचार्याः, विभागाध्यक्षाः, शोधछात्राः, मुख्यवक्तृत्वेन समागताः आचार्याः तथा च ये विद्यार्थिनः समागताः सन्ति तेषां सर्वेषां स्वागतीकरणाय अहम् अस्माकं विश्वविद्यालयस्य सर्वदर्शनविभागस्य मान्यां सहायकाचार्यां श्री लोपामुद्रा गोस्वामी महोदयां निवेदयामि। नमस्कारः। अष्टोत्तरशतव्याख्यानमालयाः अष्टमनवमव्याख्यानमालयोः भवतां समीषां हार्दं स्वागतम्। यथा लिराजः अवदत् यत् अद्य व्याख्यानद्वयं भविष्यति। उभयस्मिन् व्याख्याने एव रवीन्द्रनाथ ठाकुर देवानां जीवन कृति तथा तेषां कृतिषु आध्यात्मिकदृष्टि इत्यादि विषये चर्चा भविष्यति। तदर्थम् अस्माकं अत्र अतिथयः विषयविशेषज्ञाः अपि राजन्ति। तदर्थम् अस्मान् बोधयितुम् अस्माकं मध्ये अद्य उपस्थिताः सन्ति। अस्माकं प्रार्थनाम् उररीकृत्य तत्र त्रिपुराविश्वविद्यालयस्य संस्कृतविभागस्य मान्याः अध्यापकाः डॉक्टर विश्वबन्धु महोदयेभ्यः अहं स्वागतं विहरामि। महोदयाः विशेषाः धन्यवादार्हाः। पुनः अस्माकं मध्ये मुख्यवक्तारूपेण उपस्थिताः सन्ति अस्माकं विश्वविद्यालयस्य कुमारभास्करवर्मा संस्कृतपुरातन अध्ययन विश्वविद्यालयस्य सर्वदर्शनविभागस्य विभागाध्यक्षाः मम गुरुचरणाः डॉक्टर रंजित कुमार तिवारी महोदयेभ्यः अपि अहं स्वागतं विहरामि। पुनः अस्माकं मध्ये अस्मान् प्रोत्साहयितुम् अथवा अस्मान् प्रेरयितुं सर्वदा एव अस्माकं विश्वविद्यालयस्य मान्याः कुलगुरवः अत्र उपस्थिताः सन्ति। महोदयेभ्यः अपि अहं स्वागतं विहरामि। पुनः विश्वविद्यालयस्य मान्याः अध्यापकाः अपि अत्र उपस्थिताः सन्ति। तेभ्यः सर्वेभ्यः अहं नमस्कारं प्रददामि। पुनः अत्र अतिथि अध्यापकाः अपि विराजन्ते, तेभ्यः अपि स्वागतं विहरामि। पुनः अस्माकं शोधछात्राः अपि अत्र उपस्थिताः सन्ति, छात्राः अपि अत्र समवेताः सन्ति। ते सर्वे व्याख्यानं श्रोतुम् उत्सुकाः वर्तन्ते। तेभ्यः सर्वेभ्यः अहं स्वागतं कृत्वा अत्रैव विरमामि। धन्यवादाः। मान्यायै आचार्यायै श्री लोपामुद्रा गोस्वामी महोदयायै हार्दं धन्यवादं विज्ञापयामि। वयं सर्वेपि जानीमः यत् अद्य कविगुरु रवीन्द्रनाथ ठाकुरस्य जयन्ती उत्सवः वर्तते। अतः इदानीम् अस्माकं कार्यक्रमो अस्ति रवीन्द्रसङ्गीतम्। अतः रवीन्द्रसङ्गीतं श्रावणाय अहम् अस्माकं विश्वविद्यालयस्य सर्वदर्शनविभागस्य शोधछात्रायै दीपशिखा घोष इत्यस्यै अहं निवेदयामि। सर्वेभ्यः नमो नमः। আগুনের পরশ মনে ছোঁয়াও প্রাণে, এ জীবন পূর্ণ করো, এ জীবন পূর্ণ করো, এ জীবন পূর্ণ করো, এ জীবন পূর্ণ করো দহন দানে, আগুনে পরশ মনে ছোঁয়াও প্রাণে, আমারে দেহ খানি তুলে ধরো, তোমারই দেবালয়ের প্রদীপ করো, আমারে দেহ খানি তুলে ধরো, তোমারই দেবালয়ের প্রদীপ করো, নিশিদিন আলোক শিখা
जो लोग गाने निषेधीन आलोक शिखा जो लोग गाने ये आগুনে পরশ মনে ছোঁয়াও প্রাণ এই জীবন পূর্ণ করো এই জীবন পূর্ণ করো এই জীবন পূর্ণ করো আধারের গায়ে গায়ে পরশ তব সারা রাত ফোটাক তারা নব নব আধারের গায়ে গায়ে পরশ তব সারা রাত ফোটাক তারা নব নব নয়নের দৃষ্টি হতে ঘুচবে কালো যেখানে পড়বে সেথায় দেখবে আলো ব্যথা মোর উঠবে জেগে ঊর্ধ্বপানে ব্যথা মোর উঠবে জেগে ঊর্ধ্বপানে এ আগুনের পরশ মনে ছোঁয়াও প্রাণে এ জীবন পূর্ণ করো এ জীবন পূর্ণ এ জীবন পূর্ণ করো এ জীবন পূর্ণ করো দহন দানে এ আগুনের পরশ মনে ছোঁয়াও প্রাণে धन्यवादः दीपशिखायै हार्दं धन्यवादं व्याहरामि। अतीव सुष्ठुस्वरेण तया रवीन्द्र जयंती उत्सव इति कार्यक्रमेऽस्मिन् रवीन्द्रसङ्गीतं श्रावितम्। अतः तस्यै पुनः पुनः धन्यवादः। वयं सर्वेपि जानीमः यत् अद्य अस्माकं मुख्यरूपेण रवीन्द्र जयंती उत्सवे व्याख्यानद्वयस्य आयोजनं भविष्यति। अस्मिन् व्याख्याने तत्र कविगुरोः रवीन्द्रनाथ ठाकुरस्य कीदृशं तेषां जीवनम् आसीत्, तेषां कीदृशाः उपदेशाः आसन्, तेषाम् आचारव्यवहाराः तथा च तेषां ये नैतिक आदर्शाः आसन् येषाम् अनुकरणम् अस्माभिः अवश्यमेव करणीयं भवति। तेषां समेषां विषये अस्माकम् अद्य व्याख्यानमाध्यमेन अत्र आलोचनं भवति। अतः तत्र व्याख्यानद्वयं वर्तते। प्रथमं व्याख्यानं भवति रवीन्द्रनाथ ठाकुरस्य औपनिषदिकी दृष्टिः इत्यस्मिन् विषये। अस्य मुख्यवक्तारः व्याख्यानकर्तारः सन्ति अस्माकं तत्र त्रिपुरा विश्वविद्यालयस्य संस्कृतविभागस्य सहायकाचार्याः, नैकशास्त्रपारङ्गताः, कृतभूरिपरिश्रमाः, आदरणीयाः आचार्याः डॉक्टर विश्वबन्धुमहाभागाः। आचार्याणां पुनः एकवारं मत्पक्षतः अहं स्वागतं व्याहरामि। तथा च द्वितीयव्याख्यानं भवति तत्र रवीन्द्रनाथ ठाकुर महोदयस्य आध्यात्मिकमुक्तिविषये। अतः अस्य व्याख्यानस्य मुख्यवक्तारः सन्ति अस्माकं विश्वविद्यालयस्य कुमारभास्करवर्मा संस्कृतपुरातनाध्ययन विश्वविद्यालयस्य सर्वदर्शनविभागस्य विभागाध्यक्षाः तथा च अस्माकं विश्वविद्यालयस्य
परीक्षा नियंत्रक महाभागाः, दर्शन संघाध्यक्षाः, माननीयाः आदरणीयाः आचार्याः डॉक्टर रणजीत कुमार तिवारी महाभागाः, आचार्येभ्यः पुनरेकवारं मत्पक्षतः अहं धन्यवादं व्याहरामि। तथा च अस्माकं कृते परमसौभाग्यस्य विषयोऽयं वर्तते यत् एतादृशे अवसरे अस्मिन् अस्माकं मध्ये अस्य कार्यक्रमस्य अध्यक्षत्वेन अस्माकम् अभिभावकाः, अस्माकं विश्वविद्यालयस्य मान्याः कुलपतिचरणाः, आदरणीयाः पूजनीयाः आचार्याः प्रह्लादराज जोशी वर्याः अपि समुपस्थिताः सन्ति। आचार्याः सर्वदा सर्वस्मिन् कार्ये अस्मभ्यं प्रेरणां प्रददति। तथा च आचार्याणां सान्निध्ये एव वयम् एतादृशं कार्यक्रमं कर्तुं सक्षमाः भवामः। अतः एतादृशेभ्यः आचार्येभ्यः मत्पक्षतः पुनरेकवारं कार्यक्रमे अस्मिन् अहं स्वागतं व्याहरामि। अतः अत्र ये गुरुचरणाः, अस्मदीयाः विश्वविद्यालयीयाः आचार्याः, विभागाध्यक्षाः, ये गुरुचरणाः आचार्याः समागताः सन्ति, तेषां सर्वेषाम् आचार्याणां पुनरेकवारं चरणकमलयोः प्रणतिपुरस्सरम् अहम् इदानीं, यतोहि समयोपि अल्पीयान् वर्तते, अतः वयम् इदानीं व्याख्यानस्य आरम्भं कुर्मः। अतः पुनरेकवारं सर्वेषाम् आचार्याणां चरणकमलयोः प्रणतिपुरस्सरम् अहं प्रथमव्याख्यानस्य आरम्भं कर्तुम् आदरणीयान् आचार्यान् डॉक्टर विश्वबंधु महाभागान् सश्रद्धं निवेदयामि। धन्यवादः। मम ध्वनि श्रूयते मान्यवर? ध्वनि श्रूयमाना? आमां श्रूयते जी, धन्यवादः। ओम द्वा सुपर्णा सयुजा सखाया समानं वृक्षं परिषस्वजाते तयोरन्यः पिप्पलं स्वादमत्ययन्यशन् अन्यो अभिचाकशीति। ओम हिरण्यमये पुरुषाय नमः। विद्या अविद्यातः परतरं तत्त्वम् अधिजिगीषु मानुनां प्रार्थनेयं कविवर रवीन्द्रनाथ ठाकुरस्य वाण्याम् इत्थम् अभिव्यक्ता जाता। खांचार पाखी छिलो सोनार खांचा टिके वनेर पाखी छिलो वने एमनी दुई पाखी दोहारे भालोबासे तबुओ काछे नाई पाए। इत्थम रवीन्द्रनाथ ठाकुर वर्येण अनेकेषाम् उपनिषद मंत्राणां व्याख्यानं विदत्तम्। औपनिषदिक्या भावनायाः आलोके रवीन्द्रभान्याः समीक्षणं विधातुं समुत्सक मनसाम् उपस्थितानां सर्वेषाम् अभिनन्दनम्। चर्चा सत्रस्य अस्य आयोजक वृन्दस्य प्राधान्येन सर्वदर्शन मंथन परिषदः आभारं ज्ञापयामि मामत्र समायोजितुम्। सत्रस्य अस्य ब्राह्मपदम् अलङ्कुर्वन्तं माननीयं कुलगुरुपादं स्वनाम श्रुत्य एव आह्लाद उत्पादकं प्रह्लाद जोशी वर्यं सादरेण नौमि। दर्शनशास्त्रीयं विमर्शमिदं मूर्तिमत् कुर्वद्भ्यः सर्वदर्शनशास्त्र विभागीय अध्यक्षवर्येभ्यः रणजीत तिवारी महोदयेभ्यः अपि आभारं ज्ञापयामि। विमर्ष्टुं विषयो अयं प्रस्तोतव्यो अस्ति रवीन्द्रनाथस्य औपनिषदिकी दृष्टिः। साक्षात्कृत धर्मिणां ऋषीणाम् अंतस्थितं प्रेम एव रवीन्द्र रचनासु प्रतिभासितं भवति। प्रतिभास्यमानम् इदं प्रेम कविता रूपेण प्रस्फुट्यते। तस्मात् एकस्यां चर्चायां रवीन्द्र रचना समीक्षा विधानम् अयुक्तियुक्तम्।
तथापि क्षुद्र प्रयत्नम् अत्र मया क्रियते। यथा संस्कृतज्ञैः अवबुध्यते एव, कवि प्रतिभा मात्रं साक्षात्कार करणेन एव फलीभूता न भवति, अपितु दृष्टस्य वर्णनात् एव सिद्धर्थताम् उपेति। विश्वकविना रवीन्द्रनाथेन औपनिषदिक तत्वानि यथा अनुभूतानि तथैव कविता रूपेण निरूपितानि तेन। स्मर्तव्यं यत् वेदे कवि ऋषयो पार्थक्यं न दृश्यते, न तो द्वयो अर्थे भैभिन्यं लक्ष्यते। कविः ऋषिवत् अनुभवति, अनुभवे आगतानां वर्णनं च विदधाति। कवि प्रतिभेयं कस्यचित् धीरस्य अमृतत्वम् इच्छता एव उद्भूता भवति। कठोपनिषदि अपि श्रूयते, परांचि खानि व्यात्रणत् स्वयंभू तस्मात् प्राङ् पश्यति नान्तरात्मन् कश्चित् धीरा प्रत्यगात्मनेक्षत् आवृत्य चक्षु अमृतत्वमिच्छन्। विश्वकवि रवीन्द्रनाथः एतादृशः एव अमृतत्वम् इच्छन् आवृत चक्षु आसीत्। अर्थात् व्यावृत्तं जातं श्रोत्रादिकम् इंद्रियादि अशेष विषयात् यस्य एतादृशः रवीन्द्रनाथ ठक्कुरा आसीत्। रवीन्द्रनाथस्य सद्यस्का अभिव्यक्ति तथ्यम इदं प्रतिपादयति। The Ish of our Upanishad, the super soul which permeates all moving things, is the God of this human universe, whose mind we share in all our true knowledge, love and service, and whom to reveal in ourselves through renunciation of self is the highest end of life. भारतीय ज्ञान परंपरायाम उपनिषदां महत् स्थानमस्ति, अतुल्यं स्थानमस्ति। भारतीय जीवनधारायाः परमं लक्ष्यं परमात्मनाः सायुज्य सिद्धिः उपनिषदां प्रतिपाद्यं। तत्तु उपनिषद संजया एव अभिव्यज्यते। उपनिषद संजयः या यौगिकी अवधारणा प्रस्फुट्यते सा कविवर रवीन्द्र भान्याम इत्थं मूर्तिमती अभूत। My religion is the reconciliation of the super personal man, the universal human spirit in my own individual being. उपनिषद कर्मतः ज्ञानं प्रति, अविद्यातः विद्यातोऽपि परात् परं ब्रह्म विद्यां प्रति, असतः सत् प्रति, तमसः आलोकं प्रति मार्गं निर्दिशति। औपनिषदिक अध्यात्मवादोऽयम् एव भारतस्य आत्मा प्राणतत्त्वम्। अनेनैव सिद्धान्तेन भारतवर्षम् एकस्मिन् सूत्रे अनुस्यूतमस्ति। रवीन्द्रनाथेन स्फुट्यतया वर्णितमेतत्। उपनिषद भारतवर्षेर ब्रह्मज्ञानेर वनस्पति ये केवल सिद्धिर प्राचुर्ये पल्लवितता नोय, एते तपस्यार कठोरता ऊर्ध्वगामी होए रेछे। अध्यात्मवादोऽयं न केवलं वैदिक काले प्रवहति स्म, अपितु उत्तर वैदिक काले पौराणिक भक्ति कालस्य विविधान् अनुभवान् आत्मनि निलीय आधुनिक काल पर्यन्तमपि क्रांत प्रज्ञानां दार्शनिकानाम् उद्गारेषु सततं प्रवाहितो दृश्यते। औपनिषदिक ब्रह्मणः सच्चित् पक्षयोः विस्तारः स्वामी विवेकानन्दे दृश्यते। तत्र तु रवीन्द्रनाथे औपनिषदिक ब्रह्मणः आनन्दरूपस्य प्रवाहो दृश्यते।
एषः आनन्दः सामान्य कवीनां कृतिषु प्रतिबिम्बितः सुख दुःख प्रकारात्मको नास्ति, अपितु सुख दुःखयोः समतावस्था वर्तते, यां तु श्रीमद्भगवद्गीता अपि गायते। एकेन समीक्षकेन रवीन्द्रनाथ विरचित द रिलीजियन ऑफ मैन इत्यस्य समीक्षाक्रमे रवीन्द्रनाथस्य चिंतन दृष्टि इत्थं निरूपिता। रवीन्द्रनाथ ठाकुर की रचनाओं में उद्भासित आनंद अति व्यापक अमृत स्वरूप अनुभव है, जिसे उपनिषद में रसो वैसह से परिभाषित कर इस विश्व संसार की सृष्टि का परम तात्पर्य बताया गया है। रवीन्द्रनाथ ठाकुर की रचनाओं में ब्रह्मवित् ब्रह्मेव भवति इस औपनिषदिकी प्रतिज्ञा के वाचक प्रतिमान नजर आते हैं। वे ऐसे ऋषि हैं जिन्होंने रसं हि अयं लब्ध्वा आनंदी भवति इस तैतरीय उपनिषद वचन के लक्ष्य पुरुष बन गए। रविंद्र काव्य जगत को उद्घाटित करने की मुख्य कुंजी है विश्व चैतन्य के साथ आत्म चैतन्य का अद्वय बोध। गायत्री मंत्र भूर्भुवस्वः की आवृत्ति और अनुभव से रविंद्रनाथ ने विश्वात्म बोध का लाभ किया। वे कहते हैं, इस मंत्र की चिंता करते हुए ऐसा लगता था कि विश्व भुवन का अस्तित्व एवं मेरा अस्तित्व एकात्म है। भूर्भुवस्वः यह भूलोक, अंतरिक्ष लोक, मैं इन सब के साथ अखंड हूं। इस विश्व ब्रह्मांड के आदि अंत में जो है वे ही हमारे मन में चैतन्य के प्रेरक हैं। इत्थम रवीन्द्रनाथस्य दर्शनम आसीत्। रवीन्द्र दर्शने उपनिषदां स्थानम अवगन्तुं ब्रह्म समाजस्य आदर्श प्रतिष्ठापकस्य तस्य पितु देवेन्द्रनाथ ठक्कुरस्य आध्यात्मिक जीवनस्य विषये काचित् आलोचना अवश्यं कर्तव्या वर्तते। राजा राममोहन रायः उपनिषदाम् एकमेव अद्वितीयं सिद्धान्तस्य आधारेण ब्रह्मोपासक ब्रह्म समाजस्य स्थापनां करोति। महर्षि देवेन्द्रनाथ ठाकुरः राममोहन रायस्य भावशिष्यः आसीत्। इत्थम् उपनिषद एव तेषां ज्ञानं ध्यानं जीवनस्य एकमात्रं साधना च आसीत्। परंतु राममोहनस्य देवेन्द्रनाथस्य च उपनिषद बोधे वैमत्यं किंचिदासीत्। राममोहनस्तु यत्र आद्य शंकर वेदान्तस्य अनुयायी आसीत्, ज्ञानमार्गस्य क्षुद्ध उपासकः आसीत्, तत्र देवेन्द्रनाथः हृदयस्य भावनायाः च मार्गे अग्रे गच्छन् आसीत्। आनंद रूपम अमृतम इत्येतद् उपनिषद वाक्यं तस्य अतीव प्रियमासीत्। तत्वबोधिनी सभायाः संस्थापकाचार्यस्य देवेन्द्रनाथस्य जीवनस्य मुख्यम् उद्देश्यमासीत् वेदांत प्रस्तावित ब्रह्म विद्यायाः प्रचारः। तेन स्पष्टतया उक्तं यत् अस्माकं मते तु वेदांतो नाम मात्रम उपनिषद प्रमाणम, तस्मात् शांकराद्वैतम वेदांत प्रमाणत्वेन अधिगन्तुं वयं न प्रस्तुता भवामः। स्पष्टमस्ति देवेन्द्रनाथस्य मतं तु आसीत् यत्र यदा शांकर वेदांतानुसारेण उपास्य उपासकयोः भेदः न भवेत् तदा कस्य उपासना भवेत्, तदा प्रेमणः उत्पत्ति हृदय कथं भवेत्, तो तस्मात् उपास्य उपासकयोर् भेदः भवेत्। देवेन्द्रनाथः एकं सत्
अस्य भावस्य अनुयायिनी सत्यपि हृदय धर्मस्य उपासकः आसीत्। तस्मात् तस्य सौंदर्य पिपासु भावुक मनः अनिर्वचनीय ब्रह्मणः स्थाने ब्रह्मणः सा पितुपुत्र पितृपुत्र सख्य संबंध स्थापित करणे तस्य लक्ष्यम आसीत्। महर्षि देवेंद्रनाथस्य एतादृशानां भावानाम् एव उत्तराधिकारी रवीन्द्रनाथ ठाकुरः आसीत्। रवीन्द्रनाथः शैशव अवस्थातः एव देवेंद्रनाथेन सह हिमालय परिवासे अपि निवसति स्म। हिमालय प्रवास क्रमे रवीन्द्रनाथः देवेंद्रनाथस्य कृते श्रीमद् भगवत गीतायाः तद अनुकूलम अनुवादां कृत्वा तं वाचयति स्म अपि। देवेंद्रनाथ विरचित ब्राह्म धर्म शीर्षक ग्रंथः उपनिषदाम् एव बांगल भाषायाम् अनुवादः आसीत्। एतस्य उपनिषद भाष्यस्य बहु प्रभावान् रवीन्द्रनाथस्य उपरि आसीत्। तस्मात् रवीन्द्रनाथस्य औपनिषदिकी दृष्टि स्वपितृवत् आनंदमार्गी आसीत्। तस्मात् एव कारणात् रवीन्द्रनाथेन ब्रह्म तुम तू इति मध्यम पुरुषत्वेन संबुध्यते। रवीन्द्रनाथस्य अनुसारं ब्रह्मणा जीवात्मनः च मध्ये प्रेम संवादः भवति। तु अद्य तु अस्य एव प्रेम संवादस्य आवश्यकता अस्ति यत्र जीवः जीवात्मनः परमात्मनः मध्ये उपास्य उपासक भेदः तु भवेत् परञ्च प्रेम संबन्धः अपि भवेत्। तु रवीन्द्रनाथस्य एतादृशीम् उपनिषदिकीं दृष्टिम् आलोचयितुम् अद्य अहम् उद्यतो अभवम्। सर्वै मम तु विचारः अत्र तु श्रुतः, तदर्थम् अहं सर्वेषां कृते अभिवादनं ज्ञापयामि। कुमार भास्कर वर्म विश्वविद्यालयेन अयम् अवसरः मत्कृते प्रदत्तः, तदर्थं विश्वविद्यालयस्य कृते अपि आदरं देयमस्ति। कुलगुरुवर्यं प्रति अभिवाद्य अहं स्ववाणीं विरमामि। सादरं नौमि। आचार्येभ्यः भूरिशः धन्यवादाः। आचार्यैः अतीव सुष्ठुशैल्या अतीव सरलभाषया रवीन्द्रनाथ ठाकुर महोदयस्य यादृशी औपनिषदिकी दृष्टिः आसीत् तस्मिन् विषये अवबोधितं वर्तते। तत्र उपनिषदः ज्ञानं वयं सर्वेपि जानीमः यत् तादृशं सरलं न भवति, बोधगम्यम् अपि कठिनं भवति। तथा बोधगम्यं तत्र सरलेन बोधगम्यम् अपि न भवति, परन्तु आचार्यैः अतीव सरलतया अतीव सुष्ठुशैल्या तत्र उपनिषदि यत् ज्ञानमस्ति तस्य सारसंक्षेपेन कवि रवीन्द्रनाथ ठाकुर दृष्ट्या यत् तेषां मतमस्ति तद् मतमनुसृत्य आचार्यैः अवबोधितं वर्तते। तथा च वयं सर्वेपि ज्ञातवन्तः यत् इयम् उपनिषत् ब्रह्मज्ञानस्य वनस्पतिरूपेण वर्तते। तथा च अस्माकम् आत्मविद्या ब्रह्मविद्या इति उपनिषत् वयं वक्तुं शक्नुमः। अतः आचार्येभ्यः पुनरेकवारं भूरिशः हार्दान् धन्यवादं विज्ञापयामि। इदानीं द्वितीयव्याख्यानं भवति। वयं सर्वेपि जानीमः यत् अद्य व्याख्यानद्वयं भवति। तत्र द्वितीयव्याख्यानमस्ति रवीन्द्रनाथ ठाकुर महोदयस्य तत्र आध्यात्मिक मुक्तिविषये। अतः अस्माकं मध्ये अस्य व्याख्यानस्य मुख्यवक्तृत्वेन विराजन्ते अस्माकं विश्वविद्यालयस्य सर्वदर्शनविभागाध्यक्षाः डॉक्टर रणजीत कुमार तिवारी महाभागाः। अतः अहम् आचार्यान् एकवारं प्रणतिपुरस्सरं हार्दं निवेदयामि। कृपया आचार्याः
स्वभाषणैः इदानीं द्वितीयव्याख्यानस्य आरम्भं कुर्वन्तु इति। मूकं करोति वाचालं पंगुं लंघ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परमादरणीयाः कुमार भास्कर वर्म संस्कृत पुरातनाध्ययन विश्वविद्यालयस्य यशस्विनः कुलगुरवः विद्वांसः आचार्याः प्रह्लादराज जोशी महाभागाः येषां सत्प्रेरणया वयं शास्त्रमन्थन अष्टोत्तरशत व्याख्यानमालायाः आयोजने प्रवृत्ताः स्मः। तेषाम् उपस्थितिः अस्माकं कृते आशीर्वादस्वरूपमेव अहं चिन्तयामि। तेभ्यः सश्रद्धं प्रणामाञ्जलिं विज्ञापयामि। सादरं वन्दनानि महोदय। अद्यतन अष्टमव्याख्यानार्थं समागताः वर्तन्ते बन्धुवर्याः आचार्य विश्वबन्धु महाभागाः। त्रिपुरा विश्वविद्यालयस्य संस्कृत विभागे आचार्याः सन्ति ते। तेषां सारगर्भितं व्याख्यानं वयं श्रुतवन्तः एव। तेषां वैदुष्य विषये पुनः कथनस्य आवश्यकता न प्रतीयते। ते संस्कृतस्य प्रचार प्रसाराय सर्वदा संलग्नाः महान्तः वैदिकाः दार्शनिकाः शास्त्रमर्मज्ञाः सन्ति। तेभ्योऽपि अहं सादरं नौमि। अत्र असमदीयाः विश्वविद्यालयीयाः आचार्याः शोधछात्राः छात्राः तत्र व्याख्यानं शृण्वन्तः सन्ति। तेषां कृते अपि अहं सादरं धन्यवादं विज्ञापयामि। यथा अस्माकं विश्वबन्धुमहोदयैः पूर्वमेव कविगुरु रवीन्द्रनाथस्य विषये तस्य औपनिषदिकी तत्र प्रभावविषये ते उक्तवन्तः सन्ति। अत एव बहु अधिकं मया वक्तव्यं नास्ति। महोदयेन तत्र बहु किञ्चित् पूर्वमेव उक्तमस्ति। महोदयस्य तत्र सम्यक् व्याख्यानार्थं पुनः अहं सादरम् अभिनन्दनं ज्ञापयामि। किञ्चित् अहं वक्तुम् इच्छामि यावत् कविगुरु रवीन्द्रनाथस्य विषये अहं जानामि। महोदयस्य ग्रन्थाः अधिकाः बङ्गभाषायाम् एव सन्ति। हिन्दीभाषायामपि तेषाम् अनुवादः, संस्कृतभाषायामपि गीताञ्जलि ग्रन्थस्य अनुवादः प्राप्यते। तत् तेषां ग्रन्थानां किञ्चित् अध्ययनेन यत् प्राप्तं तदहं किञ्चित् अत्र वक्तुम् इच्छामि। मान्याः, वयं जानीमः यत् पुरुषस्य प्रयोजनं पुरुषार्थ इति स च चतुर्विधः धर्मार्थकाममोक्षाश्च पुरुषार्थाः उदाहृताः। एते चतुर्विधाः पुरुषार्थाः मानवजीवनस्य सांसारिकस्तित्वरूपाः। येषु अन्तिमः मोक्षेति तदा प्राप्यते यदा प्रथमत्रय धर्म अर्थ कामेभ्यः सम्यक् सन्तुष्टिर्जायते। पुनश्च उक्त धर्मार्थ कामानाम् अभ्यासो निष्पक्ष स्वच्छ निर्मल मस्तिष्केन करणीय इति उपदेशो प्राप्यते शास्त्रेभ्यः। येषु एकमात्रं प्रत्यासक्तिः अधमः, कयोचित् द्वयोराभ्यासो मध्यमः, तथैव कर्तव्य विवेक पुरस्सरम् एकस्मिन् काले श्रद्धा भक्तिभ्यां सह त्रयाणामेवाभ्यासो कर्तुम् अर्हति। सः सर्वोच्चः इति विदुषां मतं। यथोक्तं धर्मार्थ कामः सममेव सेव्या, यो यसक्तः स जनो जघन्यः, द्वयोस्थिताख्यं प्रवदन्ति मध्यं, स उत्तमो यो अविरतस्त्रिवर्गे। मुक्तिः मोक्षः वा प्रायशः सर्वेषां दर्शनानां वेदान्तस्य वा महत्वपूर्ण विचारविषयो वर्तते। भारतीय दर्शनं सांसारिक बन्धनात् मुक्ते दर्शनमिति वयं जानीमः। भारतीय दार्शनिकानां अस्पष्टावधारणा मान्यता चास्ति यत् व्यक्तिगतात्मनः कृते निर्धारित कर्तव्यानां निर्भीक प्रदर्शनादेव
त्रिविध दुःख मृत्यु संसार सागरेभ्यः मुक्तिर्जायते। अस्मद् भारतीयानां प्रार्थना एतदेव भवति खलु। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। अत्र मन्त्रस्य समर्थने एकैव बिन्दुः भारतीय दार्शनिकानाम् उद्देश्य मुक्तिरस्तीति। यथा स्यन्दमानाः नद्यः नामरूपे विहाय समुद्रे अस्तं गच्छन्ति तथा विद्वान् नामरूपाभ्यां पुनर्जन्मात् विमुक्तः परात् परं दिव्यं पुरुषमुपैति यथोक्तं मुण्डकोपनिषदि। यथा नद्यः स्यन्दमानाः समुद्रे अस्तं गच्छन्ति नामरूपे विहाय तथा विद्वान् नामरूपाद् विमुक्तः परात् परं पुरुषमुपैति दिव्यम्। परमात्मनः स्थानं तादृशस्थले अस्ति यत्र निरन्तरास्तित्वं, निरन्तरचेतना, निरन्तरानन्दः राजते। ब्रह्मानंद अवस्थायां मानव उच्चतम आनंदम, सर्वोच्च सुखम, चैतन्यम, सर्वविध भावना राहित्यतां, त्रिगुणकार शून्यत्वं च लभते। किंतु तत्तु एकस्मिन्नेव काले न संप्राप्यते। तदर्थम अभ्यास आवश्यकः। सा एव ब्राह्मी स्थितिरस्ति येन अंतिम क्षणे अयं ब्रह्म स्मर्यते, तेनैव ब्रह्म निर्वाणमपि संप्राप्यते। यथोक्तम् एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति, स्थित्वा स्याम् अंतकालेपि ब्रह्म निर्वाणं गच्छति। आधुनिक भारतवर्षे बंगभूमौ प्रकृति समुपासक कवि गुरु रवीन्द्रनाथ ठाकुरः स्वपितुः महर्षि देवेन्द्रनाथ ठाकुरस्य मार्गदर्शने आध्यात्मिक छत्र छायायां च वेदोपनिषद रामायण महाभारतादि ग्रंथानां सम्यक् अध्ययनं कृत्वा राष्ट्रभक्त आध्यात्मिक गीतिकार कवि रूपेण च ख्यातिर्लब्ध। उपनिषद अध्ययन प्रभावेण कविरयं विश्वव्यापी परिपूर्णतया आत्मदृष्ट्या च काव्य साधनायां निरतो जातः। तेन निगदितमस्ति आत्मपरिचय। बाल्यकालादेव उपनिषदा वृत्तिं कृत्वा मम मनः विश्वव्यापी परिपूर्णतायै आत्मदृष्ट्या स्वीकर्तुम् अभ्यासं करोमीति। तस्य संपूर्ण परिवार एव औपनिषदिक छत्रछायाम् उच्च विचारे विकसितः अभवत्। उपनयन संस्कारानन्तरं गायत्री मंत्र जप काले सर्वोच्चात्मनः सर्वत्रानुभूतिर्जायते स्म। तस्य आध्यात्मिका अनुभूतिः अस्य काव्येषु विशेष रूपेण गीतेषु प्रकटीभवति। रवीन्द्रनाथ ठाकुरस्य मुक्तिविचारः अस्मिन् ब्रह्माण्डे व्याप्ताकाशनीले एकस्मिन्नेव शब्दे सर्वेषु कणेषु परमात्मनः दिव्यस्पर्शो राराजते। एतदेव रवीन्द्रदर्शनस्य आध्यात्मिक मुक्तिः वर्तते। तेन लिखितम् आमार मुक्ति आलोय आलोय यही आकाशे, आमार मुक्ति धुलाए धुलाए घासे घासे। विश्वधातार यज्ञशाला आत्महोमे वन्य ज्वाला, जीवन जेनोदी आहुति मुक्ति आशे। कवि रवीन्द्रनाथ भारतीय मस्तिष्कस्य सर्वोत्कृष्ट सृजनात्मक प्रतिभास्वेकः मूलतः बंगभाषी लेखकः आसीत्। आंग्लभाषायाः रचनास्वपि भारतीय ज्ञानस्य प्रतिबिम्बं स्पष्टरूपेण स्थापयति। समकालीन भारतीय साहित्य जगति भारतीय उपमहाद्वीपस्य प्रसिद्ध साहित्यकार आसीत्। असौ एशिया महादेशीयः प्रथम व्यक्तिरस्ति यः 1913 ख्रीष्टाब्दे साहित्य क्षेत्रे नोबेल पुरस्कारेण सम्मानितो जातः। काव्य कला, उपन्यास, लघुकथा, नाटक, लेख, निबंध, चित्रकलादिषु पारंगतः विशेषज्ञश्चासीत्। अस्य गीतानि रवीन्द्र संगीत इति रूपेण ख्यातानि जायन्ते। समाज संस्कारक, देशभक्त, मानवतावादी रवीन्द्रनाथ सुंदर सुमधुर भक्ति काव्य सृष्टि माध्यमेन रहस्यवादी कवि रूपेण पारंपरिक भारतीय ज्ञान आधारित काव्य दर्शनस्य प्रतिपादनेन च प्रवर्ति कवीनां कृते नूतन दिशा प्रसारितवान्। मानव आत्मा ईश्वर एतेषां मध्ये संबंध स्थापनमेव अस्य मूल विषयो वर्तते। तस्य गीतांजलिः भक्ति गीतमिति।
रवीन्द्रनाथस्य एका विशिष्टा दार्शनिक दृष्टिरस्ति यस्या दिग्दर्शनं तस्य निबन्धादिषु जायते। द फिलोसफी ऑफ रवीन्द्रनाथ टैगोर नामके ग्रंथे सर्वपल्ली राधाकृष्णेनोक्तं वर्तते, रवीन्द्रनाथ इज essentially a poet, not a philosopher, though it is possible for us to gather his philosophical views from his poetry. व्याख्यानमिदं रवीन्द्रनाथस्य मुक्ति अवधारणा विषये वर्तते। तत्र रवीन्द्रनाथस्य रचित काव्येषु आध्यात्मिक मुक्ति सिद्धान्तं स्वीकृत्य समासेन किञ्चित् अहं वक्तुम् उत्सहे। रवीन्द्रनाथस्य गीताञ्जलि इति मूलग्रन्थस्य अध्ययन पुरस्सरं सन्दर्भिता अन्यान् ग्रन्थाध्ययनं विधाय किञ्चित् वक्तुम् अहम् अत्र किञ्चित् बिन्दूनाम् एतत् सङ्कलनं कृतवान् अस्मि। कवि दार्शनिक रवीन्द्रनाथ ठाकुरः स्वीय जीवने विभिन्न लेखन माध्यमेन मुक्ति विषयक स्पष्ट विचारमेकं प्रतिपादितवान् अस्ति। समकालीन भारतीय दर्शने आदर्शवादी रवीन्द्रनाथस्य विचारः गभीराध्ययनस्य बोधस्य च प्रतिमूर्ति स्वरूपं वर्तते। अस्य काव्यदर्शने उपनिषद बौद्ध धर्म वैष्णवादीनां प्रभावो दरीदृश्यते। तत्र मानवस्य कृते प्रमुखं स्थानं च राजते। अतएव असौ मानवतावादी दार्शनिक इति स्पष्टतया वक्तुं प्रभवामः। तस्य मानवतावादः अध्यात्मेन प्रभावितमिति मन्ये। तस्य कृते बाह्य जगत् मानवात्मनः दोलिका सदृशी एव अस्ति। अस्य मानवावधारणा वैष्णव संगीतस्य वैष्णव धूनस्य प्रतिध्वनिस्वरूपा तु अस्ति एव। ज्ञातमेव वर्तते यत् वैष्णववादस्य प्रमुख चिन्ता मानवस्य दिव्यकरणमिति वर्तते। किन्तु रवीन्द्रनाथस्य लक्ष्यं द्विगुणितम् इति दृश्यते। प्रथमं मानव दिव्यकरणं, द्वितीयम् ईश्वरस्य मानवीकरणं च। तन्मतानुसारं मानवीय मूल्यं शाश्वत मूल्यानुरूपं विद्यते, तथा मानवो हि सर्वोच्च मूल्यो अस्ति, येन समग्र विकास प्रक्रिया संसाध्यते। तन्मते सीमितानंत चेति द्विविधं मानव चरित्रं प्रभवति। एकत्र तु मानवः संतुष्ट्यान्वेषणम्, अपरत्र तादृश वस्तु अभिप्सां विदधाति यत् प्रपञ्चस्यास्य परिधौ एव नायाति। कश्चन मानवः जागतिक स्वार्थ पूर्त्यर्थं केषुचित् कार्येषु एव सीमाबद्धो जायते, तत्तु तस्य पशु स्वभाववशादेव। अस्माकं शरीरे जनैको विद्यते च व्यक्तित्वं व्यतिरिच्य सार्वभौमिक मनुष्यत्वम् आप्नोति। कारणं स्पष्टं वर्तते, बहुकोशिकीय शरीरमिदं जायते म्रियते च, किन्तु सार्वजनीन व्यक्तित्व मानवता शाश्वतोऽस्ति। स्वात्माकर्षणेन मानवः चिन्तन क्रियादिषु स्वस्मिन् सार्वभौमत्वम् आनेतुम् अर्हति। तदा तेनानुभूयते यत् स सर्वत्र सर्वस्मिन् अनन्त एव विद्यते। तदा एकः जन आंतरिक रूपेण सार्वभौमिक मनुष्य रूपेण अभिज्ञायते। पुनश्च नाल्पे सुखमस्ति भूमौ वा सुखमिति भावना जागृता जायते। तेन भणितं यथा, and I say of supreme man that he is infinite in his essence. He is finite in manifestation in us the individuals. तन्मतानुसारं मनुष्ये यत् अद्वितीयत्वं वर्तते तत् वस्तुतः तस्य चेतनतायाः विकासो वर्तते। तथा तदेव शनैः शनैः गभीरत्वं प्राप्नोति, यतो हि तस्मात् तस्य अमरत्व पूर्णत्व शाश्वतस्य चानुभूतिर्भवति। यथोक्तं तेन, what is unique in man is the development of his consciousness, which gradually depends as widens the realization of his immortal being, the perfect, the eternal. उपनिषत्सु अपि वर्णनं प्राप्यते आत्मज्ञान प्रसंगे। तथा च अस्ति नास्तीत्याद्याश्च यावन्तो वाङ् मनसोर्भेदा यत्रैकं भवन्ति तद् विषयाया नित्याया दृष्टे निर्विशेषतायाः। अस्ति नास्ति एकं नाना गुणवद गुणं, जानाति न जानाति क्रियावद क्रियं, फलवद फलं,
सबीजम निर्बीजम सुखम दुखम मध्यम अधमम मध्यमम शून्यम अशून्यम परोहमन्य इति वा सर्ववाक् प्रत्ययागोचरे स्वरूपे यो विकल्पयितुम् इच्छति स नूनं खमपि चर्मवेद वद्वेष्टितुम् इच्छति सोपानमिव च पद्भ्याम् आरोढुम् इच्छति जले खे च मीनानां वयसां च पदं दीक्षते नेति नेति यतो वाचो निर्वर्तन्ते इत्यादि श्रुतिभ्यः कोऽद्धावेद इत्यादि मंत्रवर्णनात् कथं तर्हि तस्य सम आत्मेति वेदनं ब्रूहि केन प्रकारेण तमहं समे आत्मेति विद्याम् अत्र आख्यायिकामाचक्षते कश्चित् किल मनुष्यो मुग्धः कैश्चिदुक्तः कस्मिंश्चित् परागे सति धिक्त्वां नासि मनुष्य इति स मुग्धतया आत्मनो मनुष्यत्वं प्रत्याययितुं कञ्चिदुप्यत्याह ब्रवीतु भवान् कोऽहमस्मीति स तस्य मुग्धतां ज्ञात्वाह क्रमेण बोधयिष्यामीति स्थावराध्यात्मभावमपोह्य न त्वमनुष्य इत्युक्तोपरराम स तं मुग्ध प्रत्याह भवान् मां बोधयितुं प्रवृत्ततूष्णीं बभूव किं न बोधयतीति ताहागेव तद्भवतो वचनं नास्त्य मनुष्य इत्युक्तेपि मनुष्यत्वमात्मनो न प्रतिपद्यते जः स कथं मनुष्यो अस्तीत्युक्तेपि मनुष्यत्वमात्मनः प्रतिपद्येत। रवीन्द्रनाथ न वासनामेव मुक्तिबाधारूपेण स्वीक्रियते तेनोक्तम् अस्ति बन्धनं बृहत् किन्तु मम हृदि व्यथा अपि दीर्घा एवं छेतुं तां यत्नरतोऽस्मि तेन स्पष्टरूपेण उक्तमस्ति यद्यपि मह्यं मुक्तिराकाङ्क्षा प्रबला तथापि तस्य आकाङ्क्षाया आशाकरणे लज्जा अपि जायते निश्चयमेतत् यत् ईश्वरः अमूल्य ऐश्वर्यस्य भण्डागारो अस्ति सैव सर्वोत्तमः बन्धुरिति किन्तु तादृश साहसोऽपि मयि न विद्यते येन मयि सन्निविष्टां कृत्रिमतां बहिर्कर्तुं शक्नोमि येन आच्छादकेन आवृतोऽस्मि तत्तु मृत्तिकया मृत्युरवयवेन च निर्मितं शरीरमात्रमेव खलु यद्यपि तमेव शरीरं जुगुप्सामि तेनैव प्रेम्णा आलिङ्गितो भवामीति मम ऋणं भाररूपं विफलता दीर्घा लज्जा गुप्ता हृदयं भारेणाक्रान्तं यदा ईश्वरस्य पुरतः स्वकल्याणाय याचनां करोमि तदा भयविह्वलता आगच्छति यत् मम प्रार्थना स्वीकृता भविष्यति न वा। स्ववासना समाप्त्यर्थमपि चेष्टारतो रवीन्द्रनाथ वैष्णव सदृश ईश्वरस्य पुरतः भावविह्वलो आत्मानं शरणागतिं पुरस्सरं सर्वदा निवेदयति। गीताञ्जल्याः एकस्मिन् गीते लिखति च आमी बहुवासनाय प्राणपणे चाई वंचित करे बाचाले मोरे ऐ कृपा कठोर संचित मोरे जीवन भरे ना चाहते मोर जा करे छोदान आकाश आलोक तनु मन प्राण दिने दिने तुमी नीते छु आमाय से महादाने रही যোগ্য করে অতি ইচ্ছার সংকট হতে বাঁচায় মোরে আমি কখনো বা ভুলি কখনো বা চলি তোমার পথের লক্ষ্য ধরে তুমি নিষ্ঠুর সম্মুখ হতে যাও এ সরে এ যে তব দয়া জানি জানি হায় নিতে চাও বলে ফিরাও আমায় পূর্ণ করিয়া লবে এ জীবন তব মিলনের যোগ্য করে आधा इच्छार संकट होते बाचाए मोरे। रवीन्द्रनाथस्य आध्यात्मिक लेखनं नैवेद्यतः आरभ्यते तथा च गीताञ्जल्याम् आध्यात्मिक दार्शनिकायामयोः पूर्णस्वरूपं प्राप्नोति। सत्यस्य एकस्मिन् पक्षे मुक्तिरस्ति तथा अपरपक्षे संयमः। एक पक्षस्यानुसारम् अग्निर्ज्वलति तर्हि अपरपक्षानुगुणम् आनन्दादेव सर्वं जायते। एकत्र नियमस्य तिरस्करणम् अन्यत्र मुक्तेः संभावनायाः निरस्तीकरणमस्ति। स्वयं परम सत्तापि स्वतंत्र अस्वतंत्र द्वयमेवास्ति। ब्रह्म सत्कारणात् बद्धो आनन्दात् मुक्तो वर्तते। वयमपि तदा एव मुक्ति उपभोगं कर्तुं प्रभवामः यदा सत्यस्य बन्धनं स्वीकुर्मः। लाभ क्षति टानाटानी अति सूक्ष्म भोग्न अंश भागे कलह संशय सहेनो আর জীবনের খণ্ড খণ্ড করে দণ্ডে দণ্ডে ক্ষয় এই যে পথে আনন্ত লোকে চলিয়াছে ভীষণ নীরবে সে পথ প্রান্তের এক পার্শ্বে রাখো মোরে নিরখির বিরাট স্বরূপ
जुग जुगान्तरे। घरे ठिकाना होलो ना गो, मन करे तबु जाई जाई, ध्रुव तारा तुमी जेथा भाग सेदि करे केर पथि चिनि नाय। तन्मतानुसारं नैतिक नियमानां मुख्योद्देश्यं स्वात्म नियंत्रण प्राप्तिरस्ति। अतएव आत्मनियंत्रणम् अनिवार्यतया विधेया। उच्यते तेन यत् आनंद मुक्ति नियमे च आत्मानम् अभिव्यक्तं कर्तुं यः जानाति सैव परमानंद साधको भवितुम् अर्हति। तस्य दृढ़ विश्वासो वर्तते मुक्ति प्राप्त्यर्थम् आत्मज्ञानार्थं मोक्ष प्रतिबंधकाज्ञानन्धकारस्य नाश आवश्यकः इति यथोक्तं भगवता आदिशंकराचार्येण। मोक्ष प्रतिबंधन निवृत्ति मात्रमेव आत्मज्ञानस्य फलम्। अविद्या कल्पित भेद निवृत्ति मात्रमेव आत्मज्ञानस्य फलम्। पुनश्च यथा बुद्ध्याद्याहृतम्य शब्दाद्यर्थस्य विक्रिय एव सन बुद्धि वृत्य विवेक विज्ञानेन अविद्ययोपलब्धा आत्मा कल्पते। एवमेव आत्मानात्म विवेक ज्ञानेन बुद्धिवृत्त्या विद्यया असत्य स्वरूपयैव परमार्थतो अविक्रिय एवं आत्मा विद्वान् उच्यते। अहमिदं शरीरं ममेदं धनं सुखी दुखी चाहमित्येव आदिलक्षणस्तद्विपरीतः ब्रह्मात्म प्रत्ययोपजननात् ब्रह्मैवाहम् अस्मै संसारीति विनष्टेष्व विद्या ग्रंथिषु तन्निमित्तः कामा मूलतो विनश्यन्ति। रवीन्द्रनाथस्य विश्वासः यत् दिव्यात्मानं ज्ञात्वैव कश्चन मृत्यु विनाशादिषु विजयं प्राप्तुम् अर्हति, नास्ति अन्यः कश्चन पन्था। तस्य दार्शनिक प्रवृत्तयः आध्यात्मिक दृष्ट्या प्रस्फुटितः भूत्वा काव्याकारे परिणताः जायन्ते। कवीनाम् आत्मा तेषां जीवनस्य आत्मा भवति खलु। कवे काव्यमेव आत्मा खलु। तत्रैव गीता उपनिषद अद्वैत वेदांत भक्ति दर्शनस्य अद्भुत प्रभावो दरीदृश्यते। स्वात्म नियंत्रणमेव मुक्तेर्मूल मंत्रमिति उद्घोषितं वर्तते कवि रवीन्द्रनाथेन काव्य माध्यमेन। मानव कारुण्यं गुरुदेव रवीन्द्रनाथ ठाकुरस्य जीवन दर्शने प्रमुखं स्थानं धारयति। ते भारत जनानां दारिद्र्य दशया अतिशय आकृष्टाः आसन्। एषा स्थितिः तेषां जीवन दृष्टिकोणे महान्तं प्रभावं प्राकटयत्। गुरुदेवस्य व्यक्तित्वस्य अपरः पक्षः अपि अत्यन्तं महत्त्वपूर्णः आसीत्। मानवस्य निर्णयं कृत्वा तं क्रियायां परिवर्तयितुं दृढसङ्कल्पशक्तौ तेषां दृढविश्वासः आसीत्। ते एवं मन्यते यत् किमपि कार्यं वयं कर्तुम् इच्छामः तत्र न कदापि व्यक्तेः वा समाजस्य आत्मगौरवम् आहतं स्यात्, न च कदाचन तादृशं कर्म कार्यं येन आध्यात्मिकं लौकिकं च जीवनं द्विधा भवेत्। गीतांजलि गानेषु कविना रवीन्द्रनाथेन स्वाभिव्यक्तिः आध्यात्मचिन्तनं जीवन दर्शनं प्रकृतिचित्रणं भावाभिव्यक्तिः इत्यादीनां दृष्ट्या आत्मानं प्रकटितं। तदर्थमेव तेन कविगुरोः रूपेण ख्याति प्राप्ता। न केवलम् एतावत् गुरुदेवः रवीन्द्रनाथ भारत ऋषीणां मध्ये गण्यन्ते जे भारतीयतां सार्वभौम मानवता दृष्ट्या अभिव्यक्तवन्तः सन्ति। अहं स्वस्य व्याख्यानम् अत्रैव समापयामि। धन्यवादः। नमस्कारः। आचार्येभ्यः भूरिशः धन्यवादाः। आचार्याः अतीव सरलतया, यतोहि तत्र ज्ञानस्य बहवः विषयाः भवन्ति। तत्र ये सिद्धान्ताः कवि गुरु रवीन्द्रनाथ ठाकुर महोदयस्य गीतानां संगीतानां तत्र लेखानां माध्यमेन ये तत्र सिद्धान्ताः प्रतिपादिताः तेषां विषये एवं प्रकारेण एकस्मिन्नेव व्याख्याने तत्र वक्तुं तत्र ज्ञातुं वयं न शक्नुमः। तथापि सारसंक्षेपेण भवतु, सारभूतरूपेण भवतु, आचार्यैः अतीव सारसंक्षेपेण तत्र या मूलबिन्दुः अस्ति तस्मिन् विषये तत्र यः सारभूत अर्थः अस्ति तस्योपरि अतीव सारसंक्षेपेण आचार्येण स्वभाषणमाध्यमेन अस्मभ्यं ज्ञानं प्रदत्तम्। अतः आचार्येभ्यः पुनः पुनः भूरिशः धन्यवादाः।
अस्माकं कृते परमसौभाग्यस्य विषयः अस्ति यत् अस्माकं मध्ये अस्माकं कुमारभास्करवर्मा संस्कृतपुरातनाध्ययनविश्वविद्यालयस्य अभिभावकाः, अस्माकं कुलपतिचरणाः, कुलगुरवः, आचार्याः, आदरणीयाः, नैकशास्त्रपारङ्गताः विद्वांसः, आचार्याः प्रह्लादराजोषिवर्याः अस्माभिः सह समुपस्थिताः सन्ति। अतः वयम् इच्छामः यत् अत्र अवसरे अस्मिन् आचार्याणां तत्र पक्षतः अपि वयम् आशीर्वचनं श्रोतुकामाः अत्र उपस्थिताः स्मः। अतः वयम् आचार्याणां पक्षतः अपि किञ्चित् आशीर्वचनं श्रोतुम् अहम् आचार्येभ्यः अनुरुन्धे। नमस्सर्वेभ्यः। अद्य वयं सर्वेपि रवीन्द्रस्य जन्मदिनस्य आचरणं कुर्वन्तः स्मः। यद्यपि मे मासस्य 7 दिनाङ्के जन्मदिनाङ्कः तस्य, तथापि बङ्गालराज्ये विशेषरूपेण वैशाखमासस्य 25तमे दिने तस्य जन्मदिनस्य आचरणं क्रियते। एतत् सर्वं वयं जानीमः। सर्वदर्शनविभागेन व्याख्यानमालायाः आरम्भः कृतः। शुभे मुहूर्ते अयं कार्यक्रमः आरम्भः जातः। अत एव महता वेगेन व्याख्यानमाला अनुवर्तते। कदाचित् मम भाति IPL मध्ये यथा वैभव सूर्यवंशी महोदयेन अल्पेनैव कालेन शतकं तत्र कृतं, तथा अस्य व्याख्यानमालायाः लक्ष्यं यदस्ति 800 तत् शीघ्रमेव प्राप्यते इति भाति। महान् आनन्दः जायते। छात्राः अपि सोत्साहेन अत्र भागग्रहणं कुर्वन्तः सन्ति। विशेषरूपेण अद्य व्याख्यानद्वयम् अस्माभिः श्रुतं। विश्वबन्धुमहोदयः यथा विश्वामित्रः विश्वस्य मित्रं विश्वामित्रः, एवं विश्वबन्धुः विश्वस्य बन्धुः विश्वबन्धुमहोदयः अस्माभिः सह अत्र सम्पृक्तः। महोदयस्य कदाचित् मेलनम् अभवत् न वा न स्मरामि। भवतः नाम श्रुतं। मम मित्रं तत्र सुमन् महोदय तत्र अस्ति एव भवद्भिः सह। सर्वे मिलित्वा, अनन्तरं भवतां कुलपति महोदय अपि गंगाप्रसाद महोदय अपि अतीव सुपरिचितः। एवं भवतां मित्राः ये सन्ति, भवतां कारणतः त्रिपुरा विश्वविद्यालयस्य संस्कृतविभागः इतोपि वर्धते। सुष्ठु व्याख्यानं भवद्भिः कृतं। महान् आनन्दः जातः। वयं शिक्षाशास्त्रज्ञाः। अहं शिक्षाशास्त्रविभागे पाठयामि। तत्र वयं विवेकानन्दमहोदयस्य शिक्षादर्शनं, रामकृष्णपरमहंसस्य शिक्षादर्शनम्, एवं कविगुरु रवीन्द्रनाथस्य शिक्षादर्शनम् अपि वयं पाठयामः। शिक्षाविषये महोदयस्य चिन्तनं किम् आसीत्, कथं भूतं स्यात् शिक्षा अस्माकं देशे, कथं शिशवः शिक्षणीयाः इति विषये महोदयस्य स्पष्टता आसीत्। अत एव शान्तिनिकेतनम् इति नामकरणं कृतं। यत्र शान्तेः आवासः भवति तत् शान्तिनिकेतनं। तत्र विद्यालयस्य आरम्भः कृतः। वयं तत्र बहवः वादाः सन्ति शिक्षाविभागे, शिक्षाक्षेत्रे। प्रकृतिवादिनः इति, आदर्शवादिनः इति इत्यादि रूपेण। रवीन्द्रनाथ महोदयः प्रकृतिवादी आसीत्। नाम तस्य एकं कथनम् आसीत्, द चाइल्ड इज नॉट एन एम्प्टी वेसल टू बी फिल्ड विथ नॉलेज। बालकः शिशुः रिक्त कूपी इव न भवति। बालकस्य विकासाय अस्माभिः ज्ञानं देयम् इति नास्ति। बालकः स्वयं जिज्ञासु भवति, तस्मिन् ते गुणाः भवन्ति। अतः यदा यदा सः इच्छति प्रकृतौ प्रकृत्या सह तस्य सम्बन्धः भवेत्। उदाहरणार्थं छात्राणां कृते पतङ्गानां विषये न पाठनीयम् अस्माभिः। छात्राः उद्याने प्रेषणीयाः। बालोद्यानमिति किण्डर् गार्डन् इति उच्यते। बालोद्याने छात्राः क्रीडन्तः तत्र यान् अथवा यं विषयं ते पश्यन्ति, पदार्थं वा वस्तुजातं
पश्यन्ति तदा ते अध्यापकम् आहूय प्रश्नं कुर्युः। पतङ्गः दृष्टः चेत् अयं कः प्राणिविशेषः, पक्षिविशेषः कः, एवं यदि पुष्पं पश्यन्ति पुष्पस्य विषये ज्ञातुम् अध्यापकाः नाम छात्रस्य यदा जिज्ञासा भवति तदा एव पाठनीयमिति महोदयस्य चिन्तनमासीत्। एवं सर्वाङ्गीणविकासाय सः पाठनं करोति स्म। शान्तिनिकेतनं स्थापितं, तेन एव इदानीं विश्वभारतीरूपेण प्रसिद्धः जातः। तत्र विशेषः भवन्तः सर्वे जानन्ति, यथा गुरुकुलेषु वृक्षस्य अधः उपविश्य पाठनादिकं भवति स्म, तथैव अत्रापि भवति स्म। एवं रूपेण महोदयस्य विचाराः, रवीन्द्रसङ्गीतम् अस्माभिः श्रुतम् अद्य, महोदयस्य औपनिषदिकी दृष्टिः का आसीत्, एवं नैके विचाराः अस्माभिः अद्य श्रुताः सन्ति। एवं महोदयस्य विचाराणां प्रचारः अस्माभिः करणीयः, यावत् शक्यं तेषां गीताञ्जलेः अध्ययनं विशेषरूपेण अस्माभिः करणीयं। यत्र प्रसिद्धं सर्वे जानन्ति तदहं पुनः एकम् एव वाक्यम् उक्त्वा एतत् करोमि, यत्र तस्यां वेर् माइंड इज फ्री ऑफ फियर इति उच्यते, तत्र जहाँ न डर हो मन का कोई इत्यादि रूपेण विशेषरूपेण गीतानि तत्तेन लिखितानि सन्ति, प्रेरणादायकानि गीतानि सन्ति। तेषाम् अध्ययनं करणीयं, क्रियान्वयनं च करणीयं। पुनरेकवारं सर्वदर्शनविभागस्य शोधछात्रैः सर्वैः मिलित्वा शास्त्रमन्थनं या परिषत् स्थापिता महता वेगेन बहु सुष्ठु चलत् अस्ति। प्रायः किमपि गिन्निस् रेकार्ड् भवन्तः कुर्वन्ति वा इति मम भाति। तथा भवताम् उत्साहः एवमेव अनुवर्तयेत इति आशीर्वचनम् उक्त्वा विरमामि। धन्यवादः। आचार्येभ्यः भूरिशः धन्यवादाः। भवताम् अत्र आशीर्वादः अस्ति अस्माभिः सह, अतः वयं चिन्तयामः यत् निश्चयेन झटिति एव वयं तत्र अस्माकं लक्ष्यं प्राप्स्यामः एव। अतः सर्वदा भवताम् आशीर्वादः अस्माभिः सह भवेत् इति अहं कामयामि। आचार्यैः अतीव अल्पसमयेन तत्र रवीन्द्रनाथ ठाकुर महोदयस्य ये विचाराः सन्ति तेषां विचाराणां माध्यमेन यः अस्माभिः स्वीकरणीयः भवति तस्मिन् विषये आचार्येण तत्र वयं सर्वेपि अवबोधिताः। अतः आचार्येभ्यः पुनः एकवारम् अहं धन्यवादं विज्ञापयामि। इदानीं कार्यक्रमः अस्ति धन्यवादज्ञापनं। यतोहि बहु समयः व्यतीतः, अतः अस्य व्याख्यानद्वयस्य अपि समापनम् इदानीं करणीयं भवति। ततः प्राक् अहं सर्वादौ धन्यवादं विज्ञापयामि अस्माकं कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालयस्य मान्येभ्यः कुलपतिचरणेभ्यः यत्किमपि कार्यक्रमः भवति तत्र सर्वत्र आचार्यः तत्र अस्मभ्यं परामर्शं ददति, तथा च कथं करणीयं कथं च न, तत्सर्वं विषये आचार्यः अस्मान् शिक्षयन्ति। अथ आचार्येभ्यः अहं धन्यवादं विज्ञापयामि यत् अतीव व्यस्ततायाः कालेपि आचार्याः अस्माकं मध्ये अत्र समुपस्थिताः सन्ति, अस्मान् अवबोधयन्तः सन्ति। अतः आचार्येभ्यः पुनरेकवारम् अहं सर्वदर्शन मंथन परिषद पक्षतः मत्पक्षतः च धन्यवादं विज्ञापयामि। इतः परं धन्यवादं विज्ञापयामि अस्माकम् अस्य कार्यक्रमस्य प्रथमव्याख्यानकर्तृभ्यः तत्र त्रिपुरा संस्कृत विश्वविद्यालयस्य संस्कृत विभागस्य अस्माकम् आदरणीयाः सहायकाचार्याः डॉक्टर विश्वबन्धु महोभागाः तत्र अस्माकम् अद्य प्रथमव्याख्यानं कृतवन्तः आसन्। अतः आचार्यैः अतीव सुश्रुतया सरलभाषया तत्र कविगुरु रवीन्द्रनाथ ठाकुर महोदयस्य यादृशी औपनिषदिकी दृष्टिः आसीत्, तथा च जीव परमात्मनोः मध्ये तत्र प्रेम सम्बन्धः भवति, तथा च अस्माकं ब्रह्मज्ञानस्य सारभूत उपनिषदेव भवति। अतः उपनिषदि यद् ज्ञानमस्ति तत् अस्माभिः अवश्यमेव तत्र ज्ञातव्यं भवति, पठितव्यं च भवति। अतः आचार्येभ्यः अहं मत्पक्षतः तथा च सर्वदर्शन मंथन परिषद पक्षतः
पुनः एकवारम् अहं भूरिशः धन्यवादं विज्ञापयामि। ततः पश्चात् अस्माकं तत्र द्वितीयव्याख्यानकर्तृभ्यः अस्माकं कुमारभास्करवर्मा संस्कृतपुरातन विश्वविद्यालयस्य सर्वदर्शनविभागाध्यक्षेभ्यः परीक्षानियन्त्रकमहाभागेभ्यः डॉक्टर रणजित कुमार तिवारी महाभागेभ्यः अपि अहं मत्पक्षतः तथा च अस्माकं सर्वदर्शन मंथन परिषद पक्षतः च हार्दं धन्यवादकुसुमाञ्जलिं विज्ञापयामि। यतोहि आचार्यैः अतीव सरलतया तत्र वयं सर्वेपि जानीमः यत् धर्मार्थकाममोक्षेषु मोक्ष एव परमपुरुषार्थः भवति, तथा च धर्मादीनाम् अनित्यतः भवति, तथा च परमपुरुषार्थ एव अस्माकं तत्र आत्यन्तिकदुःखेभ्यः निवृत्तिप्रदायिका भवति। अतः तत्र यादृशः विचारः अस्माकं कविगुरोः रवीन्द्रनाथ ठाकुर महोदयस्य आसीत्। तस्मिन् विषये आचार्यैः अतीव सुष्ठुतया वयं सर्वेपि अवबोधिताः। तथा च अनेन व्याख्यानमाध्यमेन वयं सर्वेपि ज्ञातवन्तः यत् तत्र ये उपदेशाः अस्माकं कविगुरवः भवन्तु अथवा ये शास्त्रज्ञाः सन्ति, तथा च ये पारंपरिक रूपेण ये ऋषि महर्षयः भवन्ति अथवा रवीन्द्रनाथ ठाकुर महोदय सदृशाः ये गुरवः भवन्ति, तेषां ये उपदेशाः सन्ति, ये नैतिक आदर्शाः सन्ति, तेषां सर्वेषाम् अनुकरणम् अस्माकं जीवने भवेत्, अस्माभिः करणीयं भवति। तेन अस्माकं सर्वेषां छात्रजीवनानां सर्वेषां मानवानां कल्याणं भवति। ते कल्याणभूताः सन्ति ते उपदेशाः, अतः तेषां सर्वेषाम् अनुकरणम् अस्माकं जीवने भवेत् इति अहं कामये। अतः पुनः एकवारम् अत्र ये आचार्याः सन्ति, ये गुरुचरणाः सन्ति, तथा च कुलपतयः सन्ति, तथा च अतिथि अध्यापकाः सन्ति, अन्य अध्यापकाः अध्यापिकाः विभागाध्यक्षाः, ये शोधछात्राः सन्ति, ये विद्यार्थिनः सन्ति, मम ज्येष्ठाः कनिष्ठाः, सर्वेभ्यः सर्वाभ्यः मत्पक्षतः सर्वदर्शन मंथन परिषद पक्षतः च अहं पुनरेकवारं सश्रद्धं हार्दं धन्यवादं विज्ञाप्य इदानीं तथा च अहं धन्यवादं विज्ञापयामि। तत्र सर्वादौ अस्माकं विश्वविद्यालयस्य सर्वदर्शन विभागस्य मान्यायै सहायकाचार्यै लोपामुद्रा गोस्वामी महोदयया अतीव सम्यक् रूपेण सर्वेषाम् अतिथीनाम् आचार्याणां स्वागत भाषणं प्रदत्तम्। अतः आचार्यायै अहं धन्यवादं विज्ञापयामि। तत्पश्चात् धन्यवादं विज्ञापयामि अस्माकं विश्वविद्यालयस्य सर्वदर्शन विभागस्य छात्रायै निशिता देव्यै अनया अतीव सुष्ठुतया मंगलाचरणं विदत्तम्। अतः एवं प्रकारेण पुनरेकवारं सर्वेभ्यः आचार्येभ्यः गुरुचरणेभ्यः सर्वेभ्यः श्रोतृभ्यः च अहं हार्दं धन्यवादं विज्ञाप्य इदानीं कल्याणमन्त्रेण अस्य कार्यक्रमस्य समापनं भवति इति उद्घोषयामि। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। नमो नमः सर्वेभ्यः आचार्येभ्यः गुरुचरणेभ्यः। पुनर्मिलामः। विश्वबंधु महोदय धन्यवादः। जी जी सादरं नमो जी नमो सादरं नमो। रणजित् तिवारी महोदय भवते अपि व्याख्यानकर्तृरूपेण आगतः अद्य। भवान् अद्य इम्पैक्ट फैक्टर वा अथवा सब्स्टिट्यूट वा? IPL मध्ये इम्पैक्ट इति एकः भवति, इम्पैक्ट प्लेयर् इति भवति एकः, सब्स्टिट्यूट इति भवति तद्वत्। अस्तु पुनः मिलामः। धन्यवादः। धन्यवादः विश्वबन्धु महोदय। नमो नमः महोदय, शुभरात्रि। धन्यवाद निशिकान्त। आमां महोदय, भवताम् इतोपि महोदयस्य व्याख्यानं श्रुत्वा मम मनसि एका
वार्ता आगता यद् तिरुपतौ संस्कृतविश्वविद्यालये डॉक्टर दिलीप घोष महोदयस्य अवदानमिति रवीन्द्रनाथ टैगोर महोदयस्य यानि गीतानि अस्ति रवीन्द्रसङ्गीतं सर्वं संस्कृतभाषायाम् अनुवादं कृतवान्। तो एतत् अहं लिखितवान्। यदि एतस्य उपरि एकमेव कार्यम् अभवत् तिरुपतौ एव, और बङ्गपदस्य बङ्गभाषायां बाङ्ग्ला डिपार्ट्मेण्ट् मध्ये एव अभवत्, इदानीं पर्यन्तं कुत्रापि न अभवत्। तद् गायतु तावत्। आं महोदय, अहं भवतां मुखे बङ्गभाषा अपि श्रुतवान्, तदपि अस्माकं सौभाग्यं वर्तते। और दीक्षिका अपि बहु सुन्दरं रवीन्द्रसङ्गीतं गीतवती। दीक्षिका सुन्दरं गीतवती, अहं तु न जानामि एव न बङ्ग। सुन्दरं गीतं गीतवती, किं करिष्यामि। बङ्गभाषायां भवतु वा असमीया भवतु वा संस्कृतं भवतु। विवेक महोदय रिकॉर्डिंग ऑफ करोतु। विवेक सर। और इतोपि अनुष्ठानस्य सञ्चालकः लिराजः बहु सुन्दरेण सञ्चालनं करोति। धन्यवादः महोदय, सर्वेषाम् आशीर्वादः अस्ति, आचार्याणाम् सम्यक् आशीर्वादः आम्। अस्ति। एषः आं, कुत्र यदि गतवान्? तं विवेक सर कुत्र गतवान्? रिकॉर्डिंग पलायनं चालयन् कृतं अस्ति। यदि तम् आह्वयसूय कोऽपि न आगच्छेत् तर्हि एकाकी चलरे, एकाकी चल, एकाकी चल, एकाकी चलरे। एकाकी एव गन्तव्यम् अस्ति। पठनकाले महोदयाः मार्गदर्शनं कुर्वन्ति, तदैव करणीयमस्ति अस्माभिः। विवेक सर। महोदय नास्ति मन्ये, विवेक महोदय नास्ति। अद्य स एव अस्ति मीटिंग होस्ट, अहमपि अस्मि किन्तु नास्ति महोदय, विवेक सर। हाँ, विवेक सर अस्ति, किन्तु मन्ये तस्य नेट्वर्क् नास्ति। सर्वे गच्छामः, स्वयमेव आमां समाप्तं। महोदय। आं, शुभरात्रिः महोदय। शुभरात्रिः।